येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्तिवं तोष्टूयमानोऽप्य गुणो विभुर्विजयते तराम्। अस्तु सुप्रभातम्। अद्यतनवर्गस्य आरम्भं कुर्मः वयम्। इदानीम् अस्माकं विषयः वयं ह्यः दृष्टवन्तः। अस्माकं नुल्त्रिचौ इति सूत्रे तस्य विवरणानि चलति। तत्र भिन्नभिन्नप्रसङ्गानि, तस्य भिन्नभिन्न उदाहरणानि तत्र प्रतिपादयति। तत्र वयम् अन्तिमं तत्र दृष्टवन्तः वधहिंसायाम् इति तत्र दृष्टवन्तः। वधहिंसायाम् इत्यस्य वधकः इति उदाहरणमपि वयं दृष्टवन्तः। वधहिंसा वधकः इति वधधातु, वधधातोः एतत् दृष्टं वा न वा अहं न स्मरामि। एतद् उक्तं वा प्रतिपादितं वा वधहिंसायां? वदादेशविषये उक्तम्। वधादेशः विषयः नास्ति न, अत्र वृद्धिनिषेधः अस्ति। वधहिंसायाम् इति एकं सूत्रम् अस्ति। एतत् अहं पश्यामि, यः किञ्चित् अस्माभिः विस्मृतम् इति मन्ये। तत्र वधहिंसायाम् इति सूत्रेण तत्र निषेधः अस्ति। कस्य निषेधः? अतौ भतायाः इति वृद्धिनिषेधः अस्ति। अभवत् अभवत् वा? अस्तु अस्तु, यदि अभवत् चेत् अग्रे गच्छामि। रैट्। तर्हि पूर्वसूत्रमेव किमस्ति? रथि जभोरचि इति सूत्रं पश्यामः एकवारं। तदपि अहं किञ्चित् उक्तवान्। रथि जभोरचि इति सूत्रं, तेन सूत्रेण किं भवति इति उक्तं। तत्र अजादिप्रत्यये परे किं भवति? रथधातोः अजादिप्रत्यये परे नुमागमः भवति इति उक्तं। तस्य उदाहरणम् इदानीम् अस्माभिः द्रष्टव्यमस्ति। एवम् एवं। तर्हि तावत्पर्यन्तम् अस्माभिः दृष्टम्। ओके। अस्तु, धातुः अस्ति तत्र। कः कः धातुः अस्ति तत्र? रथि जभोः इति उक्तं। रथि जभोः इत्युक्ते रथधातु जभधातु, तयोः रथधातोः रन्धकः इति रूपं भवति, जभधातोः जम्भकः इति रूपं भवति। तत् कथं भवति इति पश्यामः। तर्हि तत्र प्रक्रिया अस्ति। अत्र धातुपाठं पश्यामः, तत् महत्त्वपूर्णम् अस्ति। तत्र धातुपाठे धातुः अस्ति। प्रथमं रथ धातुं पश्यामः। कः धातुः अस्ति? रथ। रथहिंसा सम्राध्योः, रथहिंसा सम्राध्योः इति भवति। तत्र एकवारं पश्यामः। रथ इति भवति। पश्यतु, अत्र रथ हिंसा सम्राध्योः इति अस्ति। इति अर्थद्वयमस्ति तस्य। रध्यति रध्यतः रध्यन्ति इति रूपं भवति। रध्यति रध्यतः इति तस्य क्रियारूपमस्ति। रध्यसि रध्यतः रध्यत, रध्यामि रध्यावः रध्यामः इति तस्य सिद्धरूपं भवति। रथ रथ इति धातु प्रयोगे रथ इति भवति। तर्हि अत्र एतस्मात् धातोः
रथ इति धातु रथ धातोः किं भवति इति पश्यामः। रथ इति अस्ति। रथ धातोः किं भवति अनेन सूत्रेण णुल् त्रिचुक् इति सूत्रेण तत्र णुल् प्रत्ययः भवति चेत् वु इति भवति। वु इति भवति तस्य अक आदेशः। णुल् तस्य अक आदेशः। तर्हि रथ अक इति भवति। रथ अक इति स्थिते तत्र रथिजपूरचि इति सूत्रेण नुमागमः भवति। तत्र रथ धातोः नुमागमः भवति। नुमागमः मित् अस्ति इति कृत्वा मित्तागमः भवति। नकारः इत् भवति न, तत्र मित्तागमः भवति इति कृत्वा तत् मितचो अन्त्यात् परः इति नियमः। तर्हि अन्तिम अच्युतः अनन्तरं भवति मितचो अन्त्यात् परः इति। यत्र रेफोत्तरवर्ती अकारस्य अनन्तरं भवति तत्र। तर्हि कथं भवति इति पश्यामः। मित् अस्ति, तर्हि रा अनन्तरं नुम् अनन्तरं तदनन्तरं ध अनन्तरं अक इति भवति। एतत् नुमागमः जातः अनेन सूत्रेण। एतस्य सूत्रस्य एवमस्ति। अर्थात् रथ धातु तत्र नुमागमः आगतः। तर्हि नुमागमे सति तत्र किं भवति, तस्य पुनः नुमागमस्य अनुबन्धलोपः भवति। नुमागमस्य अनुबन्धलोपे न इति अवशिष्यते। र अनन्तरं न इति अवशिष्यते। तदनन्तरं ध इति भवति। रन्थ इति भवति। अक इति भवति। तत्र रन्थ इति भवति चेत् अनुस्वारस्य तत्र नश्चापदान्तस्य झलि इति सूत्रेण तत्र किं भवति, अनुस्वारः भवति नकारस्य। तदनन्तरं पुनः तस्य अनुस्वारस्य इ परसवर्णः इति परसवर्णः रन्थ इत्येव भवति। तत्र भेदः नास्ति। तेन कारणेन पश्यामः वयं यदा तत् करणीयं नास्ति। मिलित्वा किं प्रातिपदिकं भवति, रन्धक इति प्रातिपदिकं भवति। रन्धक इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये रध्यति इति रन्धकः। रध्यति इति रन्धकः। यदा यः हिंसादिकं करोति सः रन्धकः इति उच्यते। रन्धकः इति तस्य भवति। एवं प्रयोगः भवति। सुप्रत्यये ऋत्वविसर्गे रन्धकः इति रूपं भवति। तद् रूपं तु भवन्तः जानन्ति। एवमेवं तद् एकम् अभवत्। तदनन्तरम् अस्मिन् प्रकरणे अग्रिमम् एकम् उदाहरणमपि अस्ति। कः धातुः अस्ति, जभ धातुः अस्ति। जभी तत्र गात्रविनामे इति अस्ति। जभी इति अस्ति। जभी पश्यतु, जभी इति धातु। जभी इति धातु तत्र यदा गात्रविनामे इति अस्ति। यदा यदा जम्भते इति वयं वदामः खलु, प्रातःकाले भवन्तः बहवः वर्गे उपविश्य अपि कुर्वन्ति। जम्भते जम्भेते जम्भन्ते इति अस्ति। टु यान् इति अस्ति। तस्मिन् अर्थे भवति जम्भते इति प्रयोगः, क्रियापदं भवति जम्भते इति। तत्र एवमस्ति, जभी गात्रविनामे इति अस्ति। तर्हि अत्र वयं पश्यामः जभ इति धातु। जभ धातोः जम्भकः इति रूपं भवति। जम्भति इति जम्भकः। जम्भति इति जम्भकः। यः जम्भं करोति सः जम्भकः भवति। जृम्भा इत्यपि शब्दः अस्ति एतस्य कृते, भिन्नं। यदि अत्र किं भवति इति पश्यामः। कं जभ इति भवति। जभ धातु इकारस्य लोपः अस्ति। जभ अनन्तरं पुनः अक इति भवति। जभ अक। नुल् प्रत्ययः। नुल् प्रत्ययस्य अक आदेशे युवोरनाकौ इति सूत्रं स्मरतु। युवोरनाकौ इति सूत्रेण तत्र अकादेशे
तत्र जभ अक इदानीम् अनेन सूत्रेण किं भवति यदा इदानीं वयं दृष्टवन्तः तत्र रति जभु रचि इति सूत्रेण तत्र नुमागमः भवति अत्र किञ्चित् तत्र किं भवति ज नुमागमः सर्वदा अन्तिम अच् अनन्तरं भवति अन्तिम अच् मितजो अन्त्यात् परः इति अस्ति अन्तिम अच् यत् भवति तस्य अनन्तरं भवति यत्र जभ धातोः अन्तिम अच् अस्ति जकार उत्तर अकारः तर्हि तदनन्तरं भवति ज अनन्तरं नु नुम अनन्तरम् अक इति भवति पश्यतु तत्र पुनः ज अनन्तरं तस्य तत्र अनुबन्धलोपे ज न अक क्षम्यताम् एकः अपकारः लुप्तः एकः अपकारः अपि अस्ति खलु आम् तथा भवति अस्तु ज भ अक इति अभवत् ज न अक इति अत्र पश्यतु अत्र नकारस्य अनुस्वारः भवति न शापदान्तस्य चलि इति सूत्रेण तत्र किं भवति नकारस्य अनुस्वारः भवति नकारस्य अनुस्वारः भवति चेत् तत्र किं भवति एवं भवति ज अनन्तरं किं भवति तत्र ज इति भवति अनन्तरं पुनः अनुस्वारः भवति तत्र एवं भवति जम्भ इति भवति तदनन्तरम् अक इति तत्र अस्ति प्रत्यय इदानीम् अनुस्वारस्य यै परसवर्णः सन्ति विषयः अनुस्वारस्य यै परसवर्णः इति सूत्रेण तत्र किं भवति ज अनन्तरं म अनन्तरं भ अनन्तरम् अक इति भवति एवं भवति जम्भक इति भवति मिलित्वा जम्भक इति प्रयोगः जम्भक इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययरुक्ते विसर्गे जम्भकः इति रूपं भवति जम्भकः इति रूपं भवति प्रक्रिया पूर्णम् अत्र दृश्यते एवं एतस्य प्रक्रिया भवति जम्भकः इति प्रयोगः भवति जभ अक इति भवति प्रयोगः राइट अग्रे गच्छामः अग्रिमं सूत्रमस्ति न अग्रिमम् उदाहरणमस्ति तत्र एतस्यैव किञ्चित् अग्रे विवरणमस्ति पश्यामः नेट्यलिटि रथेः इति अस्ति एकं सूत्रं 2516 सूत्रं पश्यामः 2516 तत्र एकं निषेधसूत्रमस्ति तत्र नेट्यलिटि रथेः इति एकं सूत्रं स्मरणीयम् अस्माभिः यदा इडाति प्रत्यये परे रथधातोः यदि इडागमे कृते नुमागमः न भवति इति लिट् लकारस्य विषये तु भवत्येव भिन्नः विषयः लिट् लकारस्य विषये तु भवत्येव तद् इदानीम् अस्माकं विषयः न परन्तु एवं नियमः एवमस्ति किमस्ति रथधातोः इडागमे कृते किं भवति नुमागमः न भवति इति अस्ति यदा तत्र तृच् प्रत्यये सति तत्र भिन्न भेदः अस्ति तत्र एवमस्ति रथधातु इडागमे कृते नुमागमः न भवति इति नेट्यलिटि रथेः इति सूत्रं नेट्यलिटि रथेः इति एतत् सूत्रम् अस्माभिः आनुषङ्गिकरूपेण अस्माभिः स्मर्तव्यम् एतस्यैव विषये आचार्यः अत्र उक्तवान् नेट्यलिटि रथेः इति सूत्रम् अस्माभिः स्मर्तव्यं तस्मृत्वा अग्रिम उदाहरणं प्रति वयं गच्छामः रद्धिता रद्धा वा इति अस्ति तत्र तृच् प्रत्ययः भवति तत्र किं भवति रथधातु भवति एकवारं पश्यामः पुनः रथधातु वयं पूर्वं दृष्टवन्तः तथा एवमस्ति रथधातु रथ एवं पश्यतु सकर्मकधातुः अस्ति एतस्य धातोः एतदहं पुनः किमर्थं दर्शयामि इत्युक्ते एतस्य धातोः वैशिष्ट्यं नाम एतद् वेट् अस्ति विकल्पेन इट् भवति एतस्य धातोः
वेट् इति वदति। वेट् इत्युक्ते एतत् पश्यतु, वेट् इत्युक्ते विकल्पेन इट् भवति। तद् एतस्य धातोः वैशिष्ट्यं। रथधातु वैकल्पिक इट् अस्ति, तेन कारणेन तत्र रूपद्वयं भवति। तदेव राधिता रथिता रद्धा इति रूपद्वयं तत्र तेन कारणेन तत्र एवमस्ति। पश्यामः वयं रथधातु प्रक्रियां पश्यामः। मूलधातुः अस्ति रथ, रथधातोः तृच् प्रत्ययः। तृच् प्रत्यये तत्र तृ इति अवशिष्यते। तृच् प्रत्ययः अर्धधातुकप्रत्ययः, विकल्पेन इट् भवति। विकल्पेन इट् भवति चेत् तत्र किं भवति? रथधातोः तृच् प्रत्यये अर्धधातुकं शेषः इति अर्धधातुकसंज्ञा। तत्र रथादिभ्यश्च इति तत्र एकं सूत्रं, रथादिभ्यश्च इति तद् एकं सूत्रं द्रष्टव्यं। तत्र वैकल्पिक इट् विधायकं सूत्रमस्ति, रथादिभ्यश्च इति सूत्रं। इतः पूर्वं न आगतं स्यात्। एतत् सूत्रम् एकवारं स्मरतु। रथादिभ्यश्च गणसूत्र, गणमस्ति, गणः अस्ति, रथादिगणः अस्ति। तत्र रथ हिंसा सिद्ध्योः इत्येवम् आदिभ्यः अष्टाभ्यः उत्तरस्य वलादेः अर्धधातुकस्य वा इडागमः भवति इति। इडागम वैकल्पिक इडागमः विधीयते अनेन सूत्रेण रथधातोः। एवम् अष्टधातूनाम् अस्ति सः नियमः। तेन रथादिभ्यश्च इति सूत्रम्। तर्हि रथादिभ्यश्च इति सूत्रेण तत्र विकल्पेन इडागमः। इडागमः भवति चेत् किं भवति? र अनन्तरं भवन्तः पश्यन्तु, ध अनन्तरं किं भवति? अनन्तरं इट्। इट् इत्युक्ते इ भवति। इट्टागमे इ इति अवशिष्यते। अनन्तरं प्रत्ययः तृ। इदानीं रथ इ तृ इति भवति। रथ इ तृ इति भवति। रथ इ तृ इति भवति चेत् रथधातोः नुमागमः भवितुम् अर्हति स्म। तत्पूर्वम् उक्तमस्ति, रथधातोः नुमागमः भवितुम् अर्हति स्म। तस्य निषेधः क्रियते अनेन सूत्रेण। केन सूत्रेण? एतेन सूत्रेण। एतत् नेट्यलिटि रथेः इति सूत्रेण तस्य नुमागमस्य निषेधः भवति। तस्य नुमागमस्य निषेधः भवति। नेट्यलिटि रथेः इति तत्र नुमागमस्य किं भवति? नुमागमस्य निषेधे सति तत्र किं भवति? रूपं रथितृ इति भवति। रथितृ इति प्रातिपदिकं भवति। रथितृ इति प्रातिपदिकं भवति। रथितृ इति प्रातिपदिकात् सुप्रत्ययः वयं पूर्वं दृष्टवन्तः। ऋकारान्तधातूनां प्रथमा एकवचने यथा प्रक्रिया भवति तथा अत्र प्रक्रिया भूत्वा किं भवति? रथिता इति रूपं भवति। रथिता इति रथिता, रथितारौ, रथितारः इति सिद्धरूपं भवति। रथिता, रथितारौ, रथितारः इति सिद्धरूपम् एकं भवति। एतद् वैकल्पिक इट् विषये एवं नियमः अस्ति। वैकल्पिक इट् विषयः अस्ति। तत्र किमस्ति? इति एकं सूत्रं रथिता इति अस्ति। तदनन्तरं तृच् प्रत्यये इट्टागमः न भवति चेत् वैकल्पिक इट् अस्ति खलु, रथादिभ्यश्च इति वैकल्पिक इट् अस्ति। यदि इट्टागमः न भवति चेत् तत्र किं भवति? तत्र किमपि न भवति, रथतृ इत्येव भवति। तत्र अकारादिप्रत्ययः परे नास्ति इति कृत्वा, अजादिप्रत्ययः परे नास्ति इति कृत्वा नुमागमः तु न भवत्येव। नुमागमः तु न भवत्येव। तर्हि रथिजभोरचि तु नुमागमः न भवति। केवलं तकारस्य स्थाने तत्र वयम् इतः पूर्वमपि दृष्टवन्तः, झषस्तथोर्धूर्धः इति सूत्रं। किं सूत्रमस्ति? झषस्तथोर्धूर्धः। तद् भवन्तः स्मरन्ति खलु? यदा वयम् इतः पूर्वमपि वयं दृष्टवन्तः तं सूत्रं। किमस्ति? झषस्तथोर्धूर्धः इति एतं सूत्रम् एकवारं स्मरतु। अहम् इतः पूर्वमपि दर्शितवान्। झषस्तथोर्धूर्धः इति सूत्रमस्ति।
तत्र धातूनां झष् वर्णात् परस्य तकारस्य तकारस्य च तकारादेशः इतः पूर्वमपि वयं दृष्टवन्तः तेन कारणेन अहम् अस्मिन् विषये इदानीम् अधिकं विवरणं न करिष्यामि कारणम् इतोपि बहूनि उदाहरणानि द्रष्टव्यानि सन्ति र अनन्तरं ध अनन्तरम् इदानीम् एतस्य स्थाने कः वर्णः भवति झषस्ततोर्धोतः इत्यस्य स्थाने धकारादेशः भवति राइट ध्र इति भवति खलु इति भवति एवं भवति तस्य पुनः किं भवति रथ ध्र इति भवति झलां जश्छसि इति एकं सूत्रमस्ति सन्धिसूत्रमस्ति झलां जश्छसि सन्धिविषये अधिकविवरणं तु श्वः भवति रथ ध्र इति अस्ति तत्र झलां जश्छसि इति सूत्रेण तस्य जस्त्वं भवति जस्त्वं भवति चेत् किं भवति कथं भवति र अनन्तरं द इति भवति अनन्तरं किं भवति ध्र इति भवति रध्र इति भवति रध्र रध्र इति भवति र किं भवति प्रातिपदिकं रध्र इति प्रातिपदिकम् अरे बाप्रे एतत् मुद्रणमिति कष्टमस्ति पश्यामः भविष्यति रध्र इति प्रातिपदिकं भवति पश्यतु रध्र इति प्रातिपदिकं रध्र इति प्रातिपदिके सुप्रत्यये ऋत्वे विसर्गे इदानीम् इतः एतत् प्रातिपदिकम् अभवत् तस्मात् सुप्रत्ययः ऋकारान्तशब्दः सुप्रत्ययः तर्हि रध्र इति सु तदनन्तरं ऋकारान्तप्रत्ययस्य अन्यविवरणानि भूत्वा तत्र किं भवति किं रूपं भवति रद्धा रद्धारौ रद्धारः इति सिद्धरूपं भवति तत्र रद्धा रद्धारौ रद्धारः इति तत्र इत्र अत्र एतस्य प्रयोगः भवति एतत् स्पष्टमिति मन्ये तर्हि रथधातोः एवं भवति तृच् प्रत्यये प्ररे रूपद्वयम् एकं तु रथिता इति रूपं भवति अपरं तु रद्धा इति रूपं भवति तस्य इटागमस्य अनुसारेण नुमागम इटागमस्य अनुसारेण तस्य भेदः अस्ति इति तावत्पर्यन्तम् एतत् वक्तव्यमस्ति अग्रे गच्छामः वयम् अग्रिमम् उदाहरणम् इदानीम् एतत् अभवत् इतोपि एकं सूत्रम् अग्रे वदति पश्यतु मस्जिनशोः इति सूत्रमस्ति नुमागमविधायकं सूत्रमस्ति नुमागमविधायकं सूत्रं सूत्रम् एकवारं पश्यामः मस्जिनशोर्झलि इति सूत्रमस्ति मस्ज इति धातु मस्ज धातु अस्ति मस्ज धातोः विषये अत्र अस्ति मस्ज धातोः नश धातोः च तदेव मस्जिनशोः इति मस्ज इति धातु अस्ति नश धातु एतयोः द्वयोः च किं भवति झलादिप्रत्यये परे झल् प्रत्याहारः यदि भवति झल् प्रत्याहारस्य झलादिप्रत्यये परे किं भवति झलादिप्रत्यये परे नुमागमः भवति इति उक्तं मस्ज धातु अनन्तरं नश धातु झलादिप्रत्यये परे नुमागमः भवति इति अस्ति नुमागमः एतत् सूत्रं नोट् कृत्वा स्थापनीयम् अस्माभिः तदनन्तरं वयम् एकम् एतस्य रूपं पश्यामः धातु अस्ति मस्ज इति धातु अस्ति डु मस्जौ इति धातु अस्ति मूलधातु तत्र टु टु मस्जो शुद्धौ इति मज्जति इति रूपं तु भवन्तः जानन्ति मज्जति इति रूपं भवति मज्जति मज्जतः मज्जन्ति इति रूपं भवति मज्जति मज्जतः मज्जन्ति इति मज्जसि मज्जतः मज्जथा इति तुतादिगणे अस्ति टु मस्जि शुद्धौ इति धातु
वन्यसरितो गज उन्ममज्जा इति रघुवंशे तस्य एकम् उदाहरणमपि अत्र दर्शयति। अस्तु, धातुः अस्ति मस्ज इति धातु। इदानीं वयं पश्यामः एतस्य रूपाणि कानि इति। एतस्य पश्यतु, मस्जिदशोः इति नुमागमः भवति, मङ्क्ता इति रूपं भवति। मङ्क्ता, मज्जति इति मङ्क्ता। इदानीं सर्व कर्तृर्थे अस्ति खलु, तेन कारणेन अहं यत्र भेदः अस्ति तत्र वदामि, अन्यथा तु कर्तृर्थे अस्ति प्रत्ययः। तर्हि मज्जति इति मङ्क्ता इति अस्ति। मज्जति इति मङ्क्ता इति रूपं भवति। मङ्क्ता टु मस्जौ इति मस्य धातोः तृच् प्रत्ययान्तः शब्दः मङ्क्ता इति। प्रक्रिया कथं भवति इति पश्यामः। मस्ज इति धातु, तदनन्तरं तृ इति प्रत्ययः। मस्य धातु तृ प्रत्ययः, तृच् इति चकारस्य लोपः। तदनन्तरं मस्जित् तृ इति स्थिते अनेन सूत्रेण नुमागमः भवति। नुमागमः भवति चेत् मकारोत्तरं नुमागमः भवति। मकारोत्तरं नुमागमः भवति। नुमागमे अनुबन्धलोपे न इति भवति। तदनन्तरं किं भवति, स्ज इति भवति, एवं भवति। अनन्तरं तृ इति मा न इति नुमागमः, मा न तत्र एवं भवति। तत्र मस्जिद् नसूर् इति सूत्रेण तत्र नुम् भवति। हो, अत्र एक वार्तिकमस्ति। एतद् एवं अत्र एकं वार्तिकमस्ति। तद् वार्तिकमपि अस्माभिः द्रष्टव्यम्। एतस्य वस्तुतः स्थाने भेदः अस्ति। एकनिमेषः, अन्यथा एतद् रूपसिद्धिः न भवति। पश्यामः वयम्। एवं तिष्ठतु। अत्र एवम् एकं वार्तिकमस्ति, मस्जेः अन्त्यात् पूर्वो नुम् वाच्यः इति। मस्जेः अन्त्यात् पूर्वो नुम् वाच्यः इति तत्र स्यात्। अत्र कुत्रापि वार्तिकम् एकवारं पश्यामः। मस्जेः भवन्तः लिखित्वा स्थापयन्तु। धातु एतद् वदामि। मस्जेः, मस्य धातु अस्ति। मस्जेः अन्त्यात् पूर्वो नुम् वाच्यः इति वार्तिकमस्ति। तद् अत्र न दृश्यते, भवन्तः तत्र नोट् कुर्वन्तु। मस्जेः अन्त्यात् पूर्वो नुम् वाच्यः इति अनुसारं जकारात् पूर्वं भवति। तत्र जकार सकारयोः मध्ये नुमागमः भवति। जकार सकारयोः मध्ये नुमागमः भवति। तत्र न पश्यामि अत्र कुत्रचित् तत्र। अस्तु, तर्हि कथं भवति इत्युक्ते मस् इदानीं प्रक्रियां पश्यामः। कथं भवति, मा सकारः भवति, सकारः भवति मस्, अनन्तरं न, अनन्तरं ज इति भवति। एवं पश्यति, मस् न ज त्र इति भवति। तद् वार्तिकम् एकवारं तस्य नोट् कृत्वा स्थापयतु। मस्जेरन्त्यात् पूर्वो नुम् वाच्यः इति वार्तिकमस्ति। तर्हि तद् आधारेण एवं भवति। मस्ज न मस न ज त्र इति भवति। इदानीम् एकः नियमः अस्ति, स्कोः संयोगाद्योरन्ते च इति एकं सूत्रमस्ति। स्कोः संयोगाद्योरन्ते च इति एकं सूत्रम् अस्ति। तत्र किमस्ति, स्कोः संयोगाद्योरन्ते च इति सूत्रं पश्यतु। तत्र स्कोः, तत्र पदस्य अन्ते यः संयोगः भवति, झलिपरतः वा यः संयोगः, तस्य आदिभूतयोः सकारककारयोः लोपः भवति इति अस्ति। पदस्य अन्ते संयोगः, झलिपरतः वा यः संयोगः, तस्य आदिभूतयोः सकारककारयोः लोपः भवति इति। तत्र सकार पश्यतु, अत्र मा स न ज इति संयोगः अस्ति। तदनन्तरं छल् प्रत्याहारः अपि अस्ति। तर्हि किं भवति, आदिभूतस्य सकारस्य तत्र लोपः भवति। आदिभूतस्य
सकारस्य लोपः भवति। सकारः लोपः भवति चेत् कस्य कस्य लोपः उक्तमस्ति तत्र? सकार ककारयोः लोपः। अत्र तु ककारः तु नास्ति, सकारस्य लोपः भवति। सकारस्य लोपः भवति चेत् किं भवति? पुनः पश्यामः। म अनन्तरं सकारस्य लोपः जातः, तथा अवशिष्य पुनः न, अनन्तरं ज, अनन्तरं किं भवति? किं भवति? मा न ज त्र इति भवति। मा न ज त्र इति भवति। तत्र किं भवति? पुनः चोः कुः इति सूत्रमस्ति। चोः कुः इति सूत्रेण तत्र किं भवति? तत्र जकारस्य स्थाने कुत्वं भवति। चोः कुः इति कुत्वं भवति। चोः कुः इति कुत्वं भवति चेत् मा, किञ्चित् दीर्घा प्रक्रिया अस्ति। मा न कुत्वं जकारस्य कुत्वं भवति चेत् गकारः भवति। ग अनन्तरं त्र इति भवति। पश्यतु, चोः कुः इति मा न इति भवति। तदनन्तरम् एकं सन्धिसूत्रमस्ति, खरिचा इति एकं सन्धिसूत्रमस्ति। किं सूत्रं? खरिचा इति। चर्त्वं भवति। चर्त्वम् इत्युक्ते किं भवति? चर् च चर् इत्युक्ते किं भवति? षष्ठस्थानपर्यन्तं। तर्हि किं भवति इति पश्यामः। मा न क त्र इति भवति। मा न क त्र इति भवति। मा न क त्र भवति। इदानीं किं भवति? मा न क त्र इति भवति चेत् इदानीं नकारस्य अनुस्वारः भवति। नकारस्य अनुस्वारः भवति। नकारस्य अनुस्वारः भवति चेत् किं भवति? मा अनुस्वारः तर्हि एवं भवति रूपं। मम इति नकारस्य अनुस्वारः जातः, क इति अस्ति, त्र इति अस्ति। इदानीम् अनुस्वारस्य ययि परसवर्णः, अनुस्वारस्य ययि परसवर्णः इति सूत्रेण तत्र अनुस्वारस्य स्थाने ङकारादेशः भवति, परसवर्णः भवति। ककारः इति नाम ककारस्य परसवर्णः म। तर्हि म अनन्तरं किं भवति? इदानीं ङ अनन्तरं क अस्ति एव, तत्र क अस्ति एव। पश्यतु, एवं भवति। मन्त्र इति भवति। मन्त्र इति भवति। एतद् वयम् इदानीं एतत् कुर्मः। किं कुर्मः? एतस्य वर्णयोजनं कुर्मः, संहितां कुर्मः। मा अनन्तरं ङ अनन्तरं क अनन्तरं त्र। पश्यतु, एवं मन्त्र इति प्रातिपदिकं भवति। मन्त्र इति प्रातिपदिकं। मज्जति इति मन्ता, मज्जति इति मन्ता। तस्मात् सुप्रत्यये किं भवति? मन्ता इति रूपं भवति। किञ्चित् विचित्रम् एवं किञ्चित् प्रक्रिया पश्यतु। एतावत् वयं कृतवन्तः। पश्यतु, कुतः कियत्पर्यन्तं वयम् आगतवन्तः इति वयं पश्यामः। तदनन्तरं पुनः मन्ता इति रूपं भवति। मन्त्रु इत्यस्मात् मन्ता इति रूपं भवति। अस्तु, एतावदेव अस्ति वक्तव्यम्। एतत् किञ्चित् इण्ट्रेस्टिङ्ग् अस्ति प्रक्रिया। तदनन्तरं वयम् अग्रे गच्छामः। इदानीम् अग्रिममस्ति नंष्टा नंशिता इति रूपद्वयमस्ति। नंष्टा नंशिता इति रूपद्वयमस्ति। अत्र विकल्पेन इट् अस्ति। विकल्प इट् अस्ति। नश धातु, ततः वैकल्पिक इट् अस्ति। नश धातोः रूपमस्ति। नश्यति इति नंष्टा, नंशति इति नंष्टा, अनन्तरं नाशिता इति अस्ति। तस्य नश अदर्शने इति धातु, नश इति धातु अस्ति। नश अदर्शने इति धातु भवति। तत्र नश अदर्शने इति द्विवादिगणस्य धातु। पश्यतु भवन्तः, नश अदर्शने
दिवादिगणे परस्मैपदी विकल्पेन इट् अस्ति, वैकल्पिक इट् अस्ति। वैकल्पिक इट् अस्ति इति कृत्वा तत्र किं भवति, वैकल्पिक इट् अस्ति, नश्यति नश्यतः नश्यन्ति इति रूपमस्ति, वेट् अस्ति, तेन कारणेन तत्र रूपद्वयं, तत्र नष्टा इत्यपि अस्ति, नशिता इत्यपि अस्ति। यदा इट अभावपक्षे नष्टा इति रूपम्, इट् पक्षे नशिता इति रूपं भवति, एवं रूपद्वयं भवति। तत्र प्रक्रियाम् एकवारं पश्यामः। एतस्यापि अस्माकं हस्ते धातुः अस्ति, नश् इति नश अस्ति मूलतः, परन्तु अस्माकं नश इति आवश्यकम्। नश इति धातु, नश धातोः किं भवति, नश धातोः नश अदर्शने इति नश धातु। वस्तुतः एकं सूत्रं भवन्तः जानन्तु, यस्य कस्यापि धातोः पूर्वं यदि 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 एवं, एतत् मूलतः धातु कथमस्ति इति पश्यतु। मूलधातु एवमस्ति, मूलधातु एवमस्ति, नश नश इति अस्ति मूलधातु। तर्हि नो नः इति एकं सूत्रमस्ति, नो नः। नो नः इति सूत्रेण यदा धातोः आदौ यः नकारः भवति तस्य नकारादेशः भवति, नो नः इति सूत्रं, नो नः इति सूत्रं स्मरतु। तेन कारणेन अत्र पुनः न इति भवति, एवं नश् इति, नो नः इति सूत्रेण तत्र एवं भवति, नश् इति भवति। नश् इत्यस्मात् नो नः इति नश्, नश् इत्यस्मात् किं भवति, तत्र इट्टागमः भवति, तृच् प्रत्ययः, अनुबन्धलोपः, विकल्पेन इट्टागमः, तर्हि इ तदनन्तरं तृ इति भवति। पश्यतु, नश् इ तृ, नश् इ तृ विकल्पेन इट्, तर्हि नाशीतृ इति भवति, नाशीतृ इति भवति। तर्हि नशितृ इति भवति चेत् तस्मात् नशिता इति रूपं भवति। पश्यतु, नाशीतृ इति भवति, न एकं रूपम् एतावदस्ति, सरलमस्ति, नाशीतृ। न अनन्तरं शी अनन्तरं तृ, नाशीतृ। इति प्रातिपदिकं, नशितृ इति प्रातिपदिकं, तस्मात् सुप्रत्यये तत्र नशिता नशितारौ नशितारः इति सिद्धरूपं भवति, नशिता नशितारौ नशितारः इति एकं रूपं भवति, तत्र दत्तमस्ति। अर्थात् इडागमपक्षस्य रूपम् एतत्। अनन्तरम् इडागमः नास्ति, इडागमः नास्ति चेत् साक्षात् नश् अनन्तरं तृ, नश् तृ इति भवति। नश् तृ इति भवति चेत् तत्र किं भवति, मस्जिदशोर्झलि इति सूत्रेण नुमागमः भवति, नुमागमः भवति, मस्जिदशोर्नुम इति नुमागमः भवति। नुमागमः भवति चेत् किं भवति, न अनन्तरं नुमागमः न, अनन्तरं किम् अस्ति, श, श पूर्णं न अभवत् न, श अनन्तरं तृ। इदानीं किं भवति, न न श तृ इति अस्ति। तत्र नकारः अस्ति, नकारस्य अनुस्वारः भवति, तदनन्तरं नकारस्य अनुस्वारः भवति चेत्, एकनिमेषः, नकारस्य अनुस्वारः न नम् इति भवति, नकारस्य अनुस्वारः भवति खलु। तदनन्तरं पुनः किं भवति, श इति अस्ति, न श नम श इति भवति, तृ इति अस्ति। इतोपि एकः सन्धिनियमः अस्ति, तत्र शकारस्य तत्र शकारादेशः भवति, शकारादेशः भवति। कथं, यथा वयं भ्रश्च इति सूत्रमस्ति, एतत् सूत्रं
आगतं वा न स्मरामि। उक्तमासीत् वा मया? एकं सूत्रं दर्शयामि। एकं सूत्रं पश्यतु। एतदेकं सूत्रमस्ति। एकं सूत्रं अष्टमाध्यायस्य षत्वविधायकं सूत्रं। तत्र व्रश्च भ्रज सृज मृज यज राज भ्राज छशां शः इति। तत्र छकार शकारयोः तत्र शकारान्तशब्दानां च छलि परतः तत्र किं भवति? षकारादेशः भवति। तत्र केषां? व्रश्च भ्रश्च सृज मृज यज राज भ्राज एतेषां धातूनां एतेभ्यः शब्दानां शकारान्तं यदा अन्ते भवति, अन्यथा छकारः अन्ते भवति चेत् तदनन्तरं झलि परे भवति चेत् तत्र किं भवति? पदान्ते षकार सूत्रं किञ्चित् दीर्घं सूत्रमस्ति। एवं सूत्रमस्ति। तर्हि तत्र षकारादेशः भवति षकारस्य स्थाने। तत्र अस्ति खलु अस्माकं धातु किमस्ति? तत्र एवं धातु अस्ति। तत्र एतेषां धातूनाम् एवं भवति। तर्हि अत्र इदानीं किमस्ति? अनन्तरम् एतेषां धातूनां शकारान्तशब्दानां छकारान्तशब्दानाम् इति अस्ति। अस्माकं शकारान्तशब्दः अस्ति खलु इदानीं। तत्र श इति अस्ति। श इत्यस्य स्थाने तत्र किं भवति? तत्र षकारादेशः भवति। न न इति अस्ति खलु, रैट्। न अनन्तरम् अम् नम् इति अभवत्। तत्र षकारः भवति चेत् नम् अनन्तरं षकारः। सम्यक् अस्ति खलु? सम् नम् ष तृ नम् ष तृ इति अभवत्। नम् ष तृ इति भवति चेत् किं भवति? ष्टुनाष्टुः इति सूत्रमस्ति। ष्टुनाष्टुः इति सन्ति नियमः। ष्टुनाष्टुः इति सूत्रेण तत्र तकारस्य स्थाने तवर्गस्य स्थाने तत्र तवर्गादेशः भवति। तर्हि न नम् इति भवति। नम् तदनन्तरं श इति भवति। तदनन्तरं तृ मुद्रणे किञ्चित् समयः भवति। तृ इति भवति। नंष्ट इति भवति। नंष्ट इति भवति। नंष्ट इति प्रातिपदिकं भवति। इदानीम् एतत् सर्वं योजयति चेत् किं भवति? योजयामः चेत् एवं भवति। नंष्ट इति भवति। एवं नंष्ट इति तत्र तस्मात् सुप्रत्यये तत्र नंष्ट्रा इति रूपं भवति। नंष्ट्रा इति नंष्ट्रा नंष्ट्रारौ नंष्ट्रारः इति सिद्धरूपं भवति। नंष्ट्रा नंष्ट्रारौ नंष्ट्रारः इति सिद्धरूपं भवति। एवं तत्र नाशं नश्यति इति नंष्टा नाशिता इत्यर्थे एवं प्रयोगः भवति। किञ्चित् दीर्घरूपाणि भवन्ति। केवलम् आरम्भे ण्वल्तृचौ अनन्तरं नन्दिग्रहि पचादिभ्यो लुणिन्यचः इत्यत्र अस्ति। तदनन्तरं पुनः एकैकम् उदाहरणमेव अस्ति। एतद् ण्वल्तृचौ इति अत्यन्तं महत्त्वपूर्णं सूत्रमस्ति। बहुविधरूपाणि भवन्ति एतेभ्यः एतेन सूत्रेण। तेन कारणेन अत्र एतत् अस्ति। अस्तु, अग्रे गच्छामः। इदानीं किमस्ति इति पश्यामः। तर्हि एतद् अभवत्। इदानीं नंष्ट्रा नाशिता अपि अभवत्। इदानीम् अग्रिमम् एकम् आनुषङ्गिकं सूत्रमस्ति। रभेरशब्लिटोः इति एकं सूत्रं 2581 सूत्रं पश्यामः। 2581 इति सूत्रं पश्यामः। रभेर पश्यतु सूत्रमस्ति।
तत्र रभेरश् इति रभेरश्ब्लिटोः इति अस्ति। रभ धातु, रभ धातोः शप् धातोः, रभेः शप्लिटोः इति पदे, रभेः अ शप्लिटोः इति अस्ति। रभ धातोः शप् धातोः इति रिट्लकारं विहाय अन्येषां विषये अजाति प्रत्ययपरे नुमागमः भवति। रभ इति धातोः शप् धातोः नै क्षम्यतां शप् रभ धातोः शप् त्यक्त्वा अशप् इति अस्ति। अशप् नाम किञ्चित् मम ध्यानं गतं कुत्रचित्। रभ धातोः शप् विहाय शप् प्रत्ययं विहाय अनन्तरं लिट् लकारं च विहाय अन्येषां विषये अजाति प्रत्यये परे नुमागमः भवति इति अस्ति। रभ धातु शप् प्रत्यये परे न भवति, लिट् लकारे परेपि न भवति। एतत् त्यक्त्वा अन्येषां विषये कुत्र अजाति प्रसंगे यत्र अजाति प्रत्ययः परे अस्ति चेत् नुम् इति आगमः भवति इति अस्ति। धातु अस्ति रभ। रभ धातु पश्यतु, रभ धातोः अर्थः अस्ति राभत्से इति, आनन्दे आनन्दः भवति इति, टु बि ग्लाड् इत्यर्थे रभते इति प्रयोगः। नवीनः धातुः अस्ति रभते, रभेते, रभन्ते इति अस्ति। रभसे, रभेते, रभध्वे, रभे, रभावहे, रभामहे इति सिद्धरूपं भवति। तत्र एवमस्ति रभ धातोः किं रूपमस्ति इति पश्यामः। रभ धातोः रम्भकः रब्धा इति रूपद्वयं। रभ धातोः रम्भकः रब्धा इति रूपद्वयं तत्र निष्पन्नं भवति। तत्र सरलप्रक्रिया अस्ति। रभ धातु रभ राभस्ये इति रभ धातु। अहं सर्वप्रक्रियां दर्शयामि। रभ धातोः तत्र नुल्तुचौ इति सूत्रेण नुल् प्रत्ययः भवति चेत् तस्य अनुबन्धलोपे वु इति अवशिष्यते। र अनन्तरं भ अनन्तरं वु इत्यस्य स्थाने अक आदेशः भवति। रभ अक इति अभवत्। रभेरशिप्लिटोः इति सूत्रेण नुमागमः भवति चेत् र अनन्तरं तत्र न इति भवति नुमागमे अनुबन्धलोपे। तदनन्तरम् अत्र मूलतः भ अस्ति, अक इति आदेशः अस्ति। रैट्। तदनन्तरं किं भवति? तदनन्तरम् अग्रे भवति तत्र रन भ अक इति भवति। नकारस्य अनुस्वारः भवति। नकारस्य अनुस्वारः भवति चेत् एवं भवति। नकारस्य अनुस्वारे रम् इति भवति, तदनन्तरं भ इति भवति, तदनन्तरम् अक इति भवति। अनुस्वारस्य पुनः परसवर्णः इति भवति, र इति भवति, तदनन्तरं मकारः भवति, भ इति भवति, तदनन्तरम् अक इति भवति। मिलित्वा किं रूपं भवति? मिलित्वा किं प्रातिपदिकं भवति? रम्भक इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये रुक्ते विसर्गे रम्भक इति तत्र क्रियापदं तत्र रूपं भवति। रम्भक इति रूपं भवति। रम्भते इति तत्र रभते इति तद्रूपं भवति। इति एकं रूपम् अभवत्। अपरं रूपं किमस्ति? तत्र तृच्छु प्रत्यये परे तु रब्धा इति रूपं भवति। तृच्छु प्रत्यये परे रब्धा इति रूपं भवति। तृच्छु प्रत्यये कथं भवति इति तदपि पश्यामः। रभ धातु तदनन्तरं तृच्छु प्रत्ययः। रभ धातोः तृच्छु प्रत्ययः भवति। तत्र इतः पूर्वम् अस्माभिः नुमागमः तु नास्ति, अजाति प्रत्ययः परे नास्ति इति कृत्वा तेन पुनः झषस्ततोर्धोर्थः इति सूत्रेण तत्र धकारादेशः भवति। कस्य स्थाने धकारादेशः भवति? तकारस्य स्थाने भवति खलु। तर्हि किं भवति? र भ अनन्तरं किं भवति? एवं भवति। धकारादेशः धृ इति भवति। तर्हि अभवत् रब्धृ इति भवति। रब्धृ रभ तृ इति भवति। तदनन्तरं तत्र छलां जस्तसि इति सूत्रेण तत्र जस्त्वं भवति। जस्त्वं भवति चेत् किं भवति?
जश र र ब धृ एवं पश्यतु रब्धृ इति भवति फकारस्य स्थाने बकारादेशः भवति रब्धृ इति भवति इति प्रातिपदिकम् एतस्मात् प्रातिपदिकात् सुप्रत्यये अनन्तरं तस्य अन्य प्रक्रियाः भूत्वा रब्धा इति रूपं भवति रब्धा रब्धारौ रब्धारः इति सिद्धरूपं रब्धा रब्धारौ रब्धारः इति सिद्धरूपं भवति अग्रिमं सूत्रं लभेश्च इति सूत्रमस्ति अत्रापि अत्र प्रक्रिया दर्शनीया नास्ति पूर्वप्रक्रिया रम्भकः रब्धा इव लम्भकः लब्धा इति भवति प्रक्रिया परन्तु सूत्रं पश्यामः सूत्रमेकवारं पश्यामः किमस्ति कः धातुः लभ धातु लभ इति धातु लभ डुलभश् प्राप्तौ इति अस्ति धातु डुलभश् इति मूलधातु आत्मनेपदी लभते लभेते लभन्ते इति रूपं वयं जानीमः परन्तु धातु एकवारं पश्यतु कथं पूर्णधातु कथम् अस्ति इति डुलभश् इति धातु अस्ति डुलभश् इति धातु तस्य अनुबन्धलोपे लभ इति भवति अनुबन्धलोपे लभ इति भवति मूलधातु डुलभश् इति अस्ति अनन्तरं तत्र किमस्ति तत्र प्रथमं रूपमस्ति लम्भकः लम्भकः इति अस्ति अस्माभिः एकनिमेषम् एतदपि द्रष्टव्यमस्ति खलु धातु सूत्रं पश्यामः एकवारं किं सूत्रमस्ति लभेश्च इति सूत्रमस्ति खलु लभेश्च सूत्रसंख्या 258 लभेश्च लभेः च इति सूत्रं समागमविधायकं सूत्रं लभधातोः एवमेव समानम् एतत् पूर्वतनसूत्रस्य समानं रभधातोः इव लभधातोः शप् प्रत्ययं लिट् लकारं च विहाय अन्येषां विषये अजाति प्रत्यये परे नुमागमः भवति पूर्वं यदा उक्तं रभधातोः विषये यदुक्तं तदा अत्रापि समानं समानमेव अस्ति रभधातोः विषये यदुक्तं तद् लभधातोः कृतेपि समानमस्ति अजाति प्रत्यये परे नुमागमः भवति प्रक्रिया तु इदानीं यदा यदा रभ इति पश्यतु अत्र रा इत्यस्य स्थाने ला करोति चेत् लभ इति भवति एवमेव लब्धृ इति भवति एवं भवति लब्धा इति भवति लब्धा इति लब्धा लब्धारौ लब्धारः इति एकं रूपं भवति लब्धा लब्धारौ लब्धारः इति एकं रूपं भवति अनन्तररूपं तु किं भवति लम्भकः इति रूपं भवति लम्भकः इति वयं जानीमः तत्पूर्वं यदा कृतवन्तः रम्भकः इति तदेव भवन्तः पश्यन्तु इदानीम् अहं तस्मिन् विषये विवरणं न करिष्यामि रम्भकः इत्यस्य स्थाने लम्भकः इति करणीयम् तीशसः इति 2340 द्रष्टव्यं 2340 पश्यतु तीशसः लुभ रुष ऋषः इति सूत्रं ति इति एकं पदम् ईश सः लुभ रुष ऋषः इति पदच्छेदः ति इति अस्ति ईश सः लुभ रुष ऋषः इति अस्ति तत्र विकल्पेन तत्र इट् विधायक सूत्रमस्ति वैकल्पिक इट् विधायकं सूत्रमस्ति विकल्पेन इटागमः विधीयते केषां विकल्पेन इटागमः विधीयते तकारादौ अर्धधातुके तकारादि अर्धधातुके प्रत्यये परे तकारादि अर्धधातुके प्रत्यये परे इत्युक्ते
तकारादि अर्धधातुकप्रत्यये परे इति तृच् तृच् अस्ति खलु तृच् तकारादि अस्ति अर्धधातुकप्रत्ययः अस्ति तर्हि तकारादौ अर्धधातुकप्रत्यये परे केषां केषां धातूनाम् इष सह लुभ रुष इत्येतेभ्यः विकल्पेन इटागमः भवति इति अस्ति विकल्पेन इटागमः भवति इति अस्ति कौन सा के धातवः इषु सह लुभ रुष इत्येतेभ्यः धातुभ्यः विकल्पेन इटागमः भवति विकल्पेन इटागमः भवति वैकल्पिक इटागमं विधीयते अनेन अस्माकम् इदानीम् अग्रे उदाहरणमस्ति एषिता एष्टा इति रूपद्वयम् एषिता एष्टा इति अस्ति धातु अस्ति इषु धातु इषु इच्छायाम् इति धातु इच्छत् इच्छतः इच्छन्ति इति धातु अस्ति इति क्रियारूपं भवन्तः पश्यन्तु इषु इच्छायाम् इति धातु अस्ति इष इति तस्य प्रयोगे धातुः अनुबद्धलोभे इष धातु इष धातोः तत्र किं भवति प्रक्रियां पश्यामः इष इति धातु इष धातु इषु इति अस्ति चेदपि प्रयोगे तु इष धातु भवति इषु इच्छायाम् इति अस्ति नुल् त्रिचौ इति सूत्रेण तत्र तृच् प्रत्ययः भवति तृ इति भवति तदनन्तरं विकल्पेन इटागमः भवति विकल्पेन इटागमः भवति इष इ तृ इति भवति इष इष अनन्तरं इटागमः भवति चेत् इ अनन्तरं पुनः तृ इति भवति एवं भवति इष इ तृ इति इटागमेन सह एवं भवति अनन्तरं पुगन्धलघुपथस्य इति वयं जानीमः पुगन्धलघुपथस्य इति सूत्रेण तत्र गुणः भवति चेत् एष इति भवति एष इति भवति इ इत्यस्य स्थाने गुणे ए भवति एष इ तृ एष एष इति मिलित्वा किं भवति एषितृ इति प्रातिपदिकम् एषितृ इति प्रातिपदिकं तस्मात् सुप्रत्ययः एषितृ इति भवति तदनन्तरं पुनः एषिता इति प्रातिपदिकम् इति प्रथम एकवचनं रूपम् एषिता एषितारौ एषितारः इति सिद्धरूपं भवति इति एकं रूपम् एतत् भवति तदनन्तरं तस्य अपरं रूपमपि अस्ति एषितानन्तरम् एष्टा इति रूपमस्ति एष्टा इति रूपं कथं भवति एषितृ अभवत् एषिता एषितारौ एषितारः इट्टागम अभावपक्षे इष तृ इष अनन्तरं तृ इति तिष्ठति इडागमः नास्ति इदानीम् इडागमः नास्ति चेत् इष तृ इति भवति लघुपदगुणः एष एष इति भवति लघुपदगुणः पुगन्धलघुपथस्य इति लघुपदगुणः तदनन्तरं तृ इति भवति एष तृ इति स्थिते तत्र एष तृ इति स्थिते तत्र पुनः तत्र किं भवति एष तृ इति भवति चेत् तकारस्य ष्टुत्वं भवति तकारस्य ष्टुत्वं भवति तत्र एष्ट्र इति भवति ए ष्टुनाष्टुः पश्यतु ष्टुनाष्टुः इति सूत्रेण तत्र किं भवति एष ट इति भवति एष ट इति भवति ष्टुनाष्टुः इति ष्टुत्वं भवति चेत् तत्र किं भवति एष्ट्र इति रूपं भवति एष्ट्र इति प्रातिपदिकं भवति एष्ट्र तकारस्य ष्टुत्वे एष्ट्र मिलित्वा किं भवति ये अनन्तरं
ष ईश अनन्तरं ट्र इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः एष्टा एष्टा एष्टारौ एष्टारः इति सिद्धरूपं भवति। एष्टारः इति सिद्धरूपं भवति एवं। भवतां टिप्पणी पुस्तिका एतेन एकसूत्रेण इव पूरितं भवति इति मन्ये। कारणम् अत्र बहुविध प्रक्रियाः सन्ति। इदानीम् एतस्य अर्धभागः समाप्तः इति मन्ये। एनिवे एतावत् पर्यन्तम् अभवत्। इदानीं वयम् अद्य अत्र तिष्ठामः। सहिता सोढा इति रूपद्वयं भवन्तः इदानीं पश्यतु। तत्रैव आगतः विषयः। अनन्तरं वयम् अत्र वयम् एतत् सह वयम् अत्र समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः।